परब्रह्मणे नमः। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता प्रथमोऽध्यायः। अर्जुन विषादयोगः। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवश्चैव किम कुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजावचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मो यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतु चेकितानः काशीराजश्च वीर्यवान् पुरुदिक्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधविदोत्तमः नायका मम सैन्यस्य संज्ञातं तान् ब्रवीमि भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्ति तथैव च अन्ये च बहवः शूराः मदत्ते त्यक्तजीविताः नानाशस्त्रपहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं
भीमातिरक्षितम् बलं भीमातिरक्षितम् अयनेषु च सर्वेषु अयनेषु च सर्वेषु यथा भागमवस्थिताः यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् गुरुवृद्धः पितामहः गुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः सिंहनादं विनद्योच्चैः शङ्खौ दद्मः प्रतापवान् शङ्खं दद्मौ प्रतापवान् ततः शङ्खाच्छभेर्यश्च ततः शङ्खाच्छभेर्यश्च पनवानकगोमुखाः पनवानकगोमुखाः सहसैवाभ्यहन्यन्त सहसैवाभ्यमन्यन्त सहशब्दस्तु मुलोऽभवत् सतशब्दस्तुलोभवत् शतशब्दस्तु मुलोऽभवत् सतशब्दस्तुलोभवत् ततस्वेतैर्यैर्योक्ते ततश्वेतैर्यैर्योक्ते मातिचन्दने स्थितौ महतिचन्दने स्थितौ माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतुः दिव्यौ शङ्खौ प्रदत्मतुः पाञ्चजन्यं ऋषिकेशो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महासिंहम् पौण्ड्रं दद्मौ महाशङ्खम् भीमकर्मा भृगोदरः भीमकर्मा वृकोदरः अनन्तविजयं राजा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवच्च नकुलः सहदेवश्च सुघोषामणिपुष्पकौ सुघोषामणिपुष्पकौ काश्यश्च परमेश्वासः काश्यश्च परमेश्वरः शिखण्डी च महारथः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च सात्यकी च पराजितः सात्यकी च पराजितः द्रुपदो द्रौपदेयाश्च तुमुलो व्यनुनादयन् सुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा राष्ट्रान् कपिध्वजः रातरासान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम पाण्डवः धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते इदमाह महीपते अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत रथं स्थापयमेच्युत यावदेतानिदित्येऽहम् यावदेतानिरीक्षेऽहम् योद्धुकामानवस्थितान् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे योच्यमानानवेच्चेऽहम् योच्यमानानवेक्षेऽहम् ययेतेऽत्र समागताः ययेतेऽत्र समागताः राष्ट्रराष्ट्रस्य दुर्बुद्धे रातराष्ट्रस्य दुर्बुद्धेः प्रिय किसी की शवः
मुक्तो ऋषिकेशो एवमुक्तो ऋषिकेशो गुडाकेशेन भारत गुडाकेशेन भारत सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति समवेतान् कुरूनिति तथा पश्यन्ति तान् पार्थः तत्र पश्यति तान् पार्थः पितॄन् पितामहान् पितॄन् पितामहः आचार्यान् मातुलान् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा पुत्रान् पौत्रान् सखीन् तथा श्वशुरान् सुहृदश्चैव स्वसुरान् सुहृदश्चैव रुभयो सेनयोरुभयोरपि सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् सर्वान् बन्धून् अवस्थितान्